हरि ओं बान्धवाः, अद्य वयं नाटकं सर्वं समाप्य अटनार्थं गच्छन्तः स्मः। सिंहगढ़ दुर्गः 2000 पुरातनः दुर्गः 70,600 वर्षे सञ्जाते युद्धे तानाजी मालुसारे महोदयस्य आत्मबलिदानार्थं प्रसिद्धः एषः दुर्गः बहुवारं विभिन्न राजशासकानां हस्ते गतः, यैः अत्र स्वकीयमुद्रा अंकिता। इदानीं भवन्तः तानाजी मालुसारे महोदयस्य वीरस्तम्भः पुनः तस्य प्रतिमा च अत्र द्रष्टुं शक्नुवन्ति। अन्यविशेषान् अग्रिमवीडियो मध्ये पश्यामः। राम राम। अधुना वयम् आगतवन्तः शनिवारवाटा प्रति। सम्पूर्णतया पाषाणेन निर्मितम् एतत् 63,700 वर्षे पेश्वा बाजीरावो प्रथमेन एतत् निर्मितम्। एषः 7-तलविशिष्टः प्रासादः पुणे-नगरे वर्तते। मराठा साम्राज्यस्य भव्यं केन्द्रम् आसीत्। 28,800 वर्षे कस्यचित् रहस्य अग्निकाण्डस्य कारणतः अस्य नाशः अभवत्। 73,700 वर्षे नारायणरावः, यः तदा पञ्चमः शासकः च पेशवा आसीत्, तस्य मातुलस्य रघुनाथरावस्य मातुलस्य आनन्दीभाई इत्यस्य च आदेशेन रक्षकैः हत्या कृता। एका लोकप्रिया आख्यायिका अस्ति यत् नारायणरावस्य भूतः अद्यापि पूर्णिमारात्रौ साहाय्यार्थम् आह्वयति इति। नारायणरावु पेश्वा इत्यस्य मृत्योः अनन्तरं कागा, माला, वाचवा इति आक्रोशं क्षेत्रस्य परितः कार्यं कुर्वन्तः विविधाः जनाः कथिताः। आङ्ग्लभाषायां मराठीभाषायां च लिखिते असैसिनेशन् आफ् द पेश्वा इति पुस्तके अस्याः घटनायाः विस्तरेण चर्चा वर्तते। एवमेवम् अस्माकं पुणे अटनम् अत्र समाप्यते। अस्तु बान्धवाः, अग्रिमवीडियो मध्ये मिलामः। राम राम।